व्याख्या मुद्रां करसरसिजैः पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानश्रीरमृतविशदैरंशभिः प्लावयन्माम् आविर्भूयादनघमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृतशौर्यम् इति आमुखपटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृतशौर्यमिति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते तस्मिन् महाभाष्यव्याख्याने। मान्याः, साम्प्रतं महाभाष्यस्य पंचमाध्यायस्य चतुर्थपादस्य व्याख्यानं चलति। अद्य अपूर्णी प्रामाण्योः आयनासिकायाः संज्ञायां नसं चास्थूलात् उपसर्गाच्च गन्धस्येदुत्पूतिसुसुरभिश्च सुरभिभ्यः शेषाद्विभाषा ईयसश्च एतेषां सूत्राणां व्याख्यानं जायमानं वर्तते। अद्यैव एतस्य पंचमाध्यायस्य चतुर्थपादस्य पूर्णतापि भवति। पूर्वं सूत्रं वर्तते अपूर्णी प्रमाण्योः। एतस्य सूत्रस्य विषये सूत्रमिदं व्याचक्षाणः काशिकाकारः वदति। पूर्णप्रत्ययान्ताः स्त्रीलिङ्गाः शब्दाः पूर्णिग्रहणेन अत्र गृह्यन्ते। अपूर्णी प्रामाण्योः इत्यत्र पूर्णीदिपदेन पूर्णप्रत्ययान्ताः स्त्रीलिङ्गाः शब्दाः पूर्णिग्रहणेन गृह्यन्ते। प्रमाणी इति स्वरूपस्य ग्रहणं वर्तते। प्रमाणी इति स्वरूपग्रहणं। पूर्ण्यन्तात् प्रामाण्यन्ताच्च बहुव्रीहेः अपसमासान्त प्रत्ययः भवति इति एतस्य सूत्रस्य तात्पर्यं वर्तते। कल्याणी पंचमी आसां रात्रीणां ताः कल्याणी पंचमाः रात्रयः इति अत्र उदाहरणं वर्तते। अत्र कल्याणी पंचमी यासां रात्रीणाम् इति विग्रहे यः पंचमी शब्दः वर्तते स पूर्ण प्रत्यान्तः। यतोहि पंचपूर्णम् अस्य इति विग्रहे तस्य पूर्णे डट् इति पूर्णार्थे डट् प्रत्ययः भवति। नान्तात् संख्यादेर्मट् इति सूत्रेण अत्र मडागमे सति अत्र पंचमः इति पुल्लिङ्गे टित्वान् गीस् सति अत्र पंचमी इति रूपं भवति स्त्रीलिङ्गे। अतः पूर्णी प्रत्ययान्त स्त्रीलिङ्ग शब्दः अत्र पंचमी इति शब्दः वर्तते। पूर्ण प्रत्यय स्त्रीलिङ्गाः शब्दाः पूर्णे ग्रहणे तेषां ग्रहणं भवति इति कृत्वा अत्र बहुव्रीहि समासः बहुव्रीहि समासे सति अप इति प्रत्ययः भवति समासान्त प्रत्ययः। तेन कल्याणी पंचमाः रात्रयः इति रूपं जायते। एवं कल्याणी दशमी कल्याणी दशमी आसां रात्रीणाम् इति कल्याणी दशमा रात्रयः स्त्री प्रमाणी येषाम्। स्त्री प्रमाणी इत्युक्ते स्त्री प्रमाणी अर्थात प्रमाणत्वेन येषां वर्तते ते कुटुम्बिनः स्त्री प्रमाणाः भवन्ति। अत्र प्रमाणी शब्दः अत्र गृहीतः वर्तते। अर्थात भार्या प्रधानाः इत्यर्थः। यस्य गृहे भार्यायाः एव सर्वं कार्यं चलति तस्याः निर्देशेन एव कार्यं जनाः कुर्वन्ति ते कुटुम्बिनः स्त्री प्रमाणाः भवन्ति इति तात्पर्यम्। अपि प्रधान पूर्णी ग्रहणं कर्तव्यम्। अत्र प्रधान पूर्णी ग्रहणं कर्तव्यम्। यत्र अन्य पदार्थे पूर्णी
अनुप्रविशति न केवलं वर्ति पदार्थ एव तत्र पूरण्याः प्राधान्यम्। अत्र यद् एतद् वार्तिकम् अस्ति अपि प्रधान पूरणी ग्रहणं कर्तव्यम् इत्यस्य तात्पर्यं वदति काशिकाकारः यत्र अन्य पदार्थे यस्मिन् अन्य पदार्थे पूरणी अनुप्रविशति न केवलं वर्ति पदार्थे प्रविशति तत्र पूरण्याः तत्र प्राधान्यमपि भवति। तो एवं तस्मिन् स्थले किं जायते पुंवत भाव प्रतिषेधेपि प्रधान पूरण्येन तस्य ग्रहणं भवति। तेन किं स्यात् कल्याणी पंचमी अस्मिन् पक्षे इति कल्याण पंचमी कः पक्षः अत्र न भवति इति एवं अत्र ग्राह्यते। एवं नेतुर नक्षत्र उपसंख्यानम् मृगो नेता आसाम रात्रिण इति मृगनेत्रा रात्रयः अत्रापि नेतुः नक्षत्रे उपसंख्यानम् अत्र नेतुः इत्यनेन नक्षत्र से ज्ञान भवति। मृगो नेता नेता नक्षत्रम् इत्यर्थः। तो तत्रापि मृगो नेता या आसाम रात्रिणम् अत्रापि अत्र अप्रत्ययः भवति। तेन मृगनेत्रा रात्रयः अति भवति। एवं पुण्यनेत्रः रात्रयः। नक्षत्र इति किं देवदत्त नेत्रिकाः देवदत्तः नेता अस्य तदा स कार्यं न करोति। तो एवं अत्र मृगो नेता आसाम रात्रिणाम् अत्रापि अप्रत्यय कृते सति मृगनेत्रा रात्रयः इति भवति। पुण्यनेत्राः पुष्यनेत्राः रात्रयः इत्यपि भवति। नक्षत्र इति किं देवदत्तनेत्रिकाः अत्र नक्षत्रवाची शब्दः नास्ति अत्र तु व्यक्तिवाची शब्दः वर्तते इति कृत्वा अत्र न भवति। छन्दसि च नेतुः उपसंख्यानम् छन्दसि विषये नेतृशब्दः यः कश्चन वर्तते सर्वत्र तत्र अप्रत्ययः भवति समासान्तः। यथा बृहस्पतिः नेता अस्य देशस्य इति बृहस्पति नेत्रा इति भवति। अत्रापि अप्रत्ययः जायते। एवं सोमनेत्र इति भवति। मासात् भृति प्रत्यय पूर्वपदाठय विधिः। तो मासात् भृति प्रत्यय पूर्वपदार्थ अर्थात अत्र मास वाचकः शब्दः यः वर्तते भृति प्रत्यय पूर्वपदात् तत्र भृत्य पूर्वपदः भवेत्। मासः अत्र विग्रहः भवति तस्य तया रीत्या यत् पंचकः मासः अस्य इति पंचकमासिकः। अत्र मासात् भृति प्रत्यय यदि पूर्व विधिः अत्र संपन्नः। पंचकः मासः अस्य इति पंचकमासिकः अत्र ठच प्रत्ययः जातः। मासात् भृति प्रत्यय पूर्वपदात् ठच विधि ठच प्रत्यय समासान्तः भवति। तो पंचकमासिकः कर्मकरः दशकमासिकः कर्मकरः एवं रूपेण अत्र अंशार्थेपि अत्र प्रत्ययः भवति इत्यर्थः। तो सः अस्याः अंश यद् वस्तु तत्रापि अत्र अयं प्रयोगः जायते इति तात्पर्यं भवति। तो एवं एतस्मिन् स्थले अत्र दशमासिकः इति रूपं भवति। दशकमासिकः दशकः मासः अस्य इति दशकमासिकः इति प्रयोगः भवति। अत्र ठच प्रत्यय कृते सति सो अश्यांश वनस् सोऽश्यांश वस्नभृतयः अत्र तु संख्याति सदन्तायाः कन् इति सूत्रेण अत्र कन् प्रत्ययः भवति। एवं एतस्य सूत्रस्य भूयान् विचारः अत्र काशिकाकारेण विहितः वर्तते। अधुना वयं भाष्यदृष्ट्या विचारं कुर्मः। भाष्यकारः किम् अत्र कथयति। भाष्यकारः अपि प्रधान पूरणी ग्रहणम् इत्येव तत्र वार्तिकम् अस्ति। अपि प्रधान पूरणी ग्रहणं कर्तव्यम्। प्रधानं या पूर्णी इति वक्तव्यम्।
किमर्थम यत्र पूर्णी प्रधानत्वेन भवति तत्र न भवेत् एतदर्थम। यथा इह महाभूत कल्याणी पंचमी अस्य पक्षस्य इति कल्याणी पंचमी कः पक्षात्र न भवति तेन अत्र प्रत्ययः न भवति टच प्रत्ययः अप्रत्ययः क्षमता। अथ इह कथम भवितव्यं कल्याणी पंचमी यासां रात्रिणाम् अत्र कथम भवितुमर्हेत् इति प्रश्नः। उच्यते कल्याणी पंचमा रात्रे इति भवितव्यम्। रात्रयः अत्र प्रधानम्, अत्र रात्रयः प्रधानत्वेन वर्तन्ते एवं तत्र कार्यं भवति, तत्र न कश्चन दोषः। अग्रे तावत् एतद् विषये उच्यते कैयटेन अत्र वर्ति पदार्थे पूर्णी न तु अन्य पदार्थः। अत्र वर्ति पदार्थ इत्युक्ते समास घटक घटके एव तत्र पूर्णी भवति, अन्य पदार्थस्य पूर्णी तस्य नास्ति। पक्षस्य तिरोहितावयव भेदस्य अन्य पदार्थत्वात्, यतोहि तत्र पक्षस्य तिरोहितावयव भेदस्य अन्य पदार्थत्वं भवति। यथा वृक्ष इत्यस्य शब्दस्य अवयवी अविधेये न तु शाखादयः अवयवाः। तो एवं अवयवी अविधेय भवति, अवयव भेदे न भवति। अनुमीयमानस्य शब्दार्थत्वात् इति अप्राधान्यम्। इसमें प्राधान्यं कथं वर्तते तदा उच्यते अनुमीयमानस्य अशब्दार्थत्वात् इत्यर्थस्य प्राधान्यम्। अनुमीयमान जो शब्दार्थ है, अन्वीयमानस्य शब्दार्थत्वात्, तो अन्वीयमान शब्दार्थत्वात् इति अप्राधान्यं पूरण्यः। यतोहि अत्र शब्दार्थस्य अन्वीयमानस्य अशब्दार्थत्वात्, अन्वीयमानः शब्दार्थः न भवति इति कृत्वा तत्र यद्यपि एवं वक्तुं शक्यते समास घटकेऽपि अन्य पदार्थत्वेन भवतु नाम तस्य स्वीकरणं न भवेत्, तर्हि अवयव भिन्नम् अवयवी न भवति, तत्र अवयवः भवन्त्येव। अतः तत्र ज्ञानं तु भवितुमर्हेत्। तदा उच्यते अनुमीयमानस्य अशब्दार्थत्वात्, अनुमीयमानः शब्दार्थः न भवति कृत्वा तस्य ग्रहणं न क्रियते इति तात्पर्यं वर्तते। अग्रे तावत् उच्यते अत्र कल्याणी पंचमी रात्रयः इति भवितव्यम् इति विषये कश्चित् वदति प्रदीपकारः। सः कथयति अत्र अवयवेन विग्रहः समुदायः उद्भूतावयव भेदः समासार्थः इति रात्रिषु पंचम्या अंतर्भावात् अन्य पदार्थत्वात् प्राधान्यं पूरण्यः भवितुमर्हति इति तस्य कथनं वर्तते। अतः अत्र कार्यं जायते। अग्रे तावत् वार्तिकम् अस्ति नेतुर्नक्षत्रे उपसंख्यानम्। नेतुः नक्षत्रे उपसंख्यानं कर्तव्यम्, अर्थात् नेत्र शब्दः यदा भवति पुष्यं नेता यासां ताः, मृगः नेता यासां ताः इति विग्रहेऽपि अत्र अपप्रत्ययः समासान्तः भवति। नेतुर्नक्षत्र उपसंख्यानम् इति व्यवस्थया इति वार्तिक व्यवस्थया। एवं छन्दसि विषये अत्र अनक्षत्रेऽपि भवति। छन्दस्य नेतुः उपसंख्यानं कर्तव्यं, सर्वथा नेत्र शब्दः वर्तते, तत्र अप्रत्ययः भवति। यथा बृहस्पति नेत्रः, बृहस्पतिः नेता यासां रात्रीणां, सोमः नेता यासां रात्रीणाम् इति विग्रहेऽपि यत्र नेत्र शब्दः वर्तते तत्रापि अप्रत्ययः यणि कृते तत्र बृहस्पति नेत्र बहुत्वविवक्षां बृहस्पति नेत्राः सोमपक्षे अत्र भवति, अत्रापि एवं सोमनेत्राः रात्रयः इति भवति। मासात् भृति प्रत्यय पूर्वपदात् ठज विधि। अत्र यदा मास शब्दः वर्तते, भृति प्रत्यय पूर्वपदात्, भृति प्रत्यय पूर्वपदात् अत्र मास शब्दात् अत्र ठञ् प्रत्ययः भवति। यथा अत्र पंचक इति शब्दः वर्तते, पंचकमासिकः।
अत्र सोष्यांश वष्णभृतयः इति सूत्रेण अत्र संख्यावाचकात् शब्दात् अत्र कन् प्रत्ययः भवति। पंचमासः अस्य भृतकस्य इति पंचकः एवं वर्तते। पंचकः मासः अस्य इति बहुव्रीहौ अत्र ठञ् प्रत्ययः, तेन अत्र पंचमासिकः, षट्मासिकः, दशमासिकः इति भवति तात्पर्यम्। तो एवं एतेषाम् अत्र विचारः सञ्जातः। अग्रे तावत् सूत्रं वर्तते अयं नासिकायाः संज्ञायां नसं चास्थूलात् इति सूत्रं वर्तते। एतस्य सूत्रस्य विषये काशिकाकारः स्वीयं व्याख्यानं प्रस्तौति। नासिकान्ताद् बहुव्रीहेः अच् प्रत्ययः एवं भूतः बहुव्रीहि समासः यत्र नासिका शब्दः अन्ते भवति। नासिकान्ताद् बहुव्रीहि तत्र अच् इति समासान्त प्रत्ययः। अग्रे किं भवति? नासिका शब्दश्च नसमादेशम् आपद्यते, अर्थात नासिका शब्दस्य स्थाने नस इति आदेशोऽपि भवति अनेनैव सूत्रेण। अस्थूलात् इति नासिका विशेषणम्, न चेत् स्थूला शब्दात् परा नासिका भवेत्। स्थूला शब्दात् परा नासिका न भवेत्। अन्य शब्दाः भवन्तु नाम, किन्तु स्थूल शब्दः न भवेत् इति तात्पर्यं वर्तते। अग्रे तावत् संज्ञायाम् इति समुदायोपाधिः वर्तते। तादृशी उपाधिः नास्ति, किन्तु तत्र संज्ञा विषये समुदायोपाधित्वेन एतस्य स्वीकर्तुं शक्यते। यथा द्रुरिव नासिका अस्य, द्रुरिव नासिका अस्य इति विग्रहे अत्र द्रु पूर्वपदं, नासिका तावत् उत्तरपदं वर्तते। तत्र किं जायते? अत्र यः अत्र यदा विग्रह एवं भूतः भवति यत् द्रुणशः द्रुरिव नासिका अस्य इति विग्रह, तो अत्र किं भवति? बहुव्रीहि समासः, नासिका इत्यस्य स्थाने नस् इति आदेशः, अय इति समासान्त प्रत्ययः। एवं सति अत्र नस् तत्र दूर द्रु नस् इति भवति। नकार नसः घटकस्य नकारस्य अत्र णत्वे कृते सति द्रुणस इति जायते, स्वादिकारे सति द्रुणसः इति भवति। एवं वाध्रीणसः वाध्री इव नासिका अस्य इति विग्रहेऽपि तथैव जायते। तत्र द्वित्वं तत्र एवं एतस्य विचारः अत्र कृतः वर्तते। अग्रे तावत् तत्रैव उच्यते यत् पूर्वपदात् संज्ञायां मगः इति सूत्रेण तत् द्रोणसः वाध्रीणसः इत्यत्र अत्र णत्वं भवति। अग्रे तत्र वर्तते गोनसः, गौरिव नासिका यस्य, गौरिव नासिका अस्य इति विग्रहे अत्र बहुव्रीहि समासः। अनेन सूत्रेण अय इति समासान्त प्रत्ययः अथ च नासिका स्थाने नस इति आदेशः, तेन गोनसः इति भवति। संज्ञायाम् इति किं? संज्ञा विषये उक्तं वर्तते तुंगनासिका, तुंगा नासिका अस्य। अत्र किं भवति? अत्र नासिका स्थाने नस इति आदेशोऽपि न भवति, अथ च अय प्रत्ययोऽपि न भवति, यतोहि अयं संज्ञा विषयः नास्ति। अतएव अस्थूलात् इति किं? स्थूलनासिका वराहः, अत्रापि स्थूल शब्दस्य योजनात्। अग्रे तावत् अपरं वार्तिकं भवति खुरखराभ्यां नस वक्तव्यः, अर्थात खुर पूर्वकः खुरा नासिका अस्य खरा नासिका अस्य इति विग्रहेऽपि अत्र नासिका शब्दस्य स्थाने नस् इत्यादेशः, अथ च
बहुव्रीहि समासः आय समासान्त प्रत्ययो भवति तेन खुरणाः खरणाः इति भवति अत्र नस् इति आदेशः भवति किन्तु अय प्रत्ययः न भवति खुरनस् इति भवति स्वादिकारि खुरणाः इति भवति अत्र अतुसन्तश्च धातु इति सूत्रेण दीर्घः भवति पक्षे अच् प्रत्ययोपि इष्यते अपरं वार्तिकं तेन खुरणशः खरणशः इत्यपि जायते यदा अप्रत्ययः भवति अत्र समासान्त प्रत्ययः शीतिना अहिना तो अत्र शीतिनाः अहिनाः अर्चनाः इति निगमे इष्यते तो शीतिनाः अर्थात् शीतिः नासिका अस्य अहिः नासिका अस्य एवं एषु स्थलेषु किं जायते अत्र नस् इति आदेशः भवति तेन शीतिनाः अहिनाः इति जायते अत्र अप्रत्ययः न भवति एवं अर्चनाः इत्यपि रूपं जायते इत्थम् एतस्य प्रयोगस्य विचारः एतस्य सूत्रस्य च विचारः अत्र सञ्जातः अत्र भाष्यकारः किं कथयति इति विषये विचारयामः भाष्यकारः केवलं खरखुराभ्यां नस् वक्तव्यः इति वचनं प्रस्तौति स्वरीत्या तेन खरणशाः खरणाः खुरणाः इति भवति अग्रे तावत् शीतिना अर्चना अहिना इति नैगिमः एते निगम दृष्ट्या अर्थात् वेद दृष्ट्या एतेषां तात्पर्यं सिद्ध्यति अर्थात् शीति शब्दात् अर्च शब्दात् अहि शब्दात् एतेभ्यः शब्देभ्यः एतेषु पूर्वपदत्वेन सत्सु अत्र नश् शब्दस्य नस्य नासिका शब्दस्य आदेश तत्र विचारः भवति तत्र नस् इति आदेशः जायते तेन शीतिनाः अर्चनाः अहिनाः इति एते प्रयोगाः सिद्ध्यन्ति एवं भाष्यकारेण अत्र अयं विचारः प्रस्तुतः अग्रे तावत् सूत्रं वर्तते उपसर्गाच्च उपसर्गाच्च इति विषये अत्र काशिकाकारः वदति उपसर्गात् परः यः नासिका शब्दः तदन्तात् बहुव्रीहेः अच् प्रत्ययः भवति नासिका शब्दश्च नसम् आपद्यते अर्थात् नासिका शब्दस्थाने नस् इति आदेशः भवति एतद् वचनम् असंज्ञार्थं वर्तते अर्थात् संज्ञा विषयकः न भवति यथा उन्नता नासिका अस्य इति उन्नसः प्रगता नासिका अस्य इति प्रणसः एवं उपसर्गात् बहुलम् इति सूत्रेण अत्र णत्वं जायते उपसर्गात् बहुलम् इत्यनेन अथ च अत्र अग्रे तावत् उच्यते वेग्रोर वक्तव्यः अर्थात् बी शब्दस्य तो एवं अत्र उच्यते प्रयोगः अत्र भवति उन्नसः प्रणसः उद्गता नासिका अस्य प्रगता नासिका अस्य इति विग्रहे अत्र उत्पदस्य प्रस्पदस्य च नासिका शब्देन समासः भवति समासाधिकार्ये सति उपसर्गाच्च इति सूत्रेण अत्र अच् समासान्त प्रत्ययः नासिका इत्यस्य स्थाने नस् इति आदेशः तेन उन्नसः प्रणसः इति रूपं जायते अत्र उपसर्गात् बहुलम् इति सूत्रेण अत्र नकारस्य णकारः भवति अतएव व्रेर ग्रो वक्तव्यः इति वार्तिकं वर्तते विगता नासिका अस्य इति विग्रह अत्रापि अनेन सूत्रेण समासः भवति अत्र एवं विगता नासिका अस्य इति विग्रह विगता नासिका विग्रह अत्र किं जायते अत्र नासिका शब्दस्थाने ग्रो इति आदेशः भवति तेन विग्रह इति भवति इत्थम् एतस्य
सूत्रस्य विचारः काशिकाग्रन्थे समागतः। भाष्यकारः अत्र अधिकं न वक्ति, केवलम् एतयोः वेर्ग्रो वक्तव्यः इत्येवम् उच्यते। अर्थात यथा नासिका अस्य इति विग्रहे नासिका शब्दस्थाने ग्र इति आदेशः भवति, तेन विग्रह इति रूपं जायते। विगता नासिका यश स विग्रह। अग्रे तावत् एकं वाक्यम् अपरमपि वर्तते, ख्यश्च विभाषा, अर्थात ख्या प्रकथने धातु, क्षम्यताम्, अत्र ख्यश्च विभाषा अर्थात नासिका इस स्थाने विकल्पेन ख्य इति आदेशः भवति। विगता नासिका अस्य इति विख्या, तस्य विग्रह इति प्रयोगो भवति, विख्या इति प्रयोगो भवति इति भाष्यस्य आशयः वर्तते। अग्रे तावत् सूत्रं वर्तते उधसो नङ्। उधः शब्दस्य अत्र कः विचारः प्रवर्तते उधसो नङ् इति सूत्रे। तत्र पूर्वं पश्यामः काशिकाग्रन्थं, काशिकाकारः किं वदति अत्र, अनन्तरं भाष्यदृष्ट्या वयं विचारं कुर्मः। अत्र एतस्मिन् सूत्रे काशिकाकारः कथयति यत् ऊधः शब्दात् परस्य ऊधः शब्दान्तस्य बहुव्रीहेः अनगादेशः भवति समासान्तः। अर्थात एवं भूतः यः बहुव्रीहि समास समस्त शब्दः यत्र ऊधः शब्दः अन्ते भवति तत्र समासान्त अनङ् प्रत्ययः भवति। यथा कुण्डमे ऊधः अस्य अस्याः इति विग्रहः वर्तते, तेन कुण्डोधस् इति भवति। अत्र अनङ् सति कुण्डोधनङ् इति जायते। अत्र ङीपिषति, अत्र उपधा लोपे सति कुण्डोघ्नि इति, अत्र कुण्डोघ्नि इति कुण्डोध्नि इति भवति। कुण्डोध्नि कुण्डोघ्नि कुण्डोघ्नि, अत्र उघस् इति शब्दः वर्तते, क्षम्यताम्, कुण्डोघ्नि घटोघ्नि इति भवति। तेन कुण्ड इव ऊघः ऊधः शब्दः कुण्ड इव ऊधः अस्य इति कुण्डोध्नि घटोध्नि इति भवति। ऊधसा अनङ् स्त्रीग्रहणं कर्तव्यम् इति अपरम् अभिवार्तिकम् अस्ति अत्र। अर्थात ऊधसा यदा अनङ् भवति तत्र स्त्रीत्व विवक्षया भवति, अन्यत्र न भवति। तेन महोधाः पर्जन्यः घटोधः धैनुकम् अत्र न भवति। इत्थम् एतत् सूत्रस्य विचारः अत्र वर्तते। भाष्यकारस्तु ऊधसो न स्त्रीग्रहणं करणीयम् इत्येव वक्ति। अर्थात ऊधसः अनङ् स्त्रीग्रहणं कर्तव्यं, तेन यत्र पुंस्त्वं वर्तते वाच्यत्वेन तत्र अनङ् इति समासान्तप्रत्ययः भवति, यथा महोधाः पर्जन्यः इति भवति। अग्रे तावत् सूत्रं वर्तते गन्धस्येदुत्पूति सुसूरभिभ्यः इति वार्तिकं वर्तते, सूत्रं वर्तते, क्षम्यताम्। एतत् सूत्रस्य विषये काशिकाकारः वदति उत पूति सुसुरभि, उत शब्दात् पूति शब्दात् सुशब्दात् सुरभि शब्दात् एतेभ्यः शब्देभ्यः परस्य गन्ध शब्दस्य किं भवति, इकारादेशो भवति समासान्तः, कुत्र बहुव्रीहि समासे। अत्र उत इत्यत्र वस्तुतः उ इति तकारः उच्चारणार्थः वर्तते। तेन उद्गतः गन्धः अस्य इति उद्गन्धी, अत्र उत्पूर्वक गन्ध शब्दः वर्तते। अत्र इ प्रत्ययः भवति, तेन उद्गन्धी जायते। एवम् एव तत्र पूत शब्दः यदा वर्तते, पूति इति शब्दः, तथापि अत्र पूति गन्धः अस्य इति पूतिगन्धी, शोभनः गन्धः यस्य इति सुगन्धी,
सुरभिगन्धः यस्य इति सुरभिगन्धी एवं एतेषु सर्वेषु स्थले अत्र उत्पूर्वकात् पूतिपूर्वकात् सुपूर्वकात् सुरभिपूर्वकात् यः गन्धशब्दः तत्र यः समासः बहुव्रीहि समासः तत्र इ इति अत्र समासान्तरप्रत्ययः भवति। तेन एते सर्वे प्रयोगाः सिद्ध्यन्ति। एतेभ्य इति किं तीव्रगन्धः वातः अर्थात् उत पूत सु सुरभि एतेषां शब्दानामेव ग्रहणं पूर्वपदत्वेन कथं कृतं, कथम एषा परिगणना कृता वर्तते इति कश्चन प्रश्नः भवेत् चेत् तर्हि उच्यते यदा एतेषां परिगणनं न भवेत्, ग्रहणं न स्यात्, तदा अत्र तीव्रः गन्धः यस्य अत्रापि इ समासान्तर प्रत्ययः स्यात्, अतएव तेषां ग्रहणं वर्तते। गन्धस्य इत्ते एकान्त ग्रहणं तेन शोभनः गन्धः अस्य सुगन्धः आपणिकः। गन्धस्य इत्ते एकान्त ग्रहणं करणीयम्, अर्थात यदा एकान्त वाक्ये भवति, यदा तद्वाक्यम् एकान्ते न प्रयुज्यते तदा न भवति तत्र इ प्रत्ययः। यथा शोभनः गन्धः अस्य इति विग्रहेपि अत्र इ प्रत्ययः न वर्तते। एवं तत्र सामान्य विचारः अत्र सिद्ध्यति। अत्र भाष्यकारः कथयति गन्धस्य इत्ते तदेकान्त ग्रहणम् इति वार्तिकमेव प्रस्तौति। गन्धस्य इत्ते तत् एकान्त ग्रहणं कर्तव्यं, यत्र एकान्तं नास्ति तत्र न भवति। यथा इम शोभना गन्धः अस्य इति सुगन्धः आपणिकः, तो आपणिकः अत्र एकान्तः नास्ति इति कृत्वा अत्र इ प्रत्ययः न भवति। अथ अनुलिप्ते कथं भवितव्यम् इति प्रश्नः भवति। अनुलिप्ते कथं स्यात् उच्यते यदि तावत् अनुगतं तदपि समीक्षितं तदा किं करणीयम् इति विग्रहः भवति। तत्र विचारः प्रवर्तते अथ अनुलिप्ते कथं भवितव्यम्, अनुलिप्ते कथं स्यात् यदि तावत् यद् अनुगतं तदपि समीक्षितं सुगन्धि इति भवितव्यं, यत् प्रशीर्णं सुगन्धः इति भवितव्यं। किं तात्पर्यं वर्तते, यत् तावत् अनुगतं तद् वर्तते तद् अभिसमीक्षितं तत्र सुगन्धि अर्थात् इ प्रत्ययान्तः भवति। यत्र प्रशीर्णं वर्तते तत् अनुगतं नास्ति तदा सुगन्धः इति भवति, अर्थात् तत्र अप्रत्ययः भवति, इ प्रत्ययः न जायते। एवम् अत्र भवति। अथानुलिप्ते कथं भवितव्यम्, तो यदि तावत् अनुगतं तद् अभिसमीक्षितुं तेन सुगन्धि इति भवितव्यम्, यत् प्रविशीर्णं तत्र सुगन्धः इति भवितव्यम्। प्रशीर्णं नाम अर्थात् विभागेन अवस्थितम् इति प्रशीर्ण शब्दस्य तात्पर्यं वर्तते। अनुगतम् इत्यस्य किं तात्पर्यं, यद् अनुगतम् इति यत् उक्तं भगवता भाष्यकारेण तस्य तात्पर्यम् अनुगतं नाम निलीनम् अविभाग। तो एवं अत्र प्रशीर्ण शब्दस्य विचारः अत्र संजातः। एवं इत्थम् एतस्य सूत्रस्य अपि विचारः सम्पद्यते। अग्रे तावत् सूत्रं वर्तते शेषाद् विभाषा इति सूत्रम्। अत्र समासान्त विधायकम् एतत् सूत्रं वर्तते, प्रसिद्धं सूत्रम्। शेषाद् विभाषा इति सूत्रस्य व्याख्यानं कुर्वन् काशिकाकारः कथयति यत् यस्माद् बहुव्रीहि समासान्तः न विहितः सः शेषः कथ्यते, अर्थात् केनापि सूत्र विशेषेण न कश्चन बहुव्रीहि समासे समासान्त प्रत्ययः निर्दिष्टः तत्र शेषाद् विभाषा इत्यनेन शेषित्वेन तेषां प्रत्ययानां ग्रहणात् वैकल्पिकः प्रयोगः भवति, अर्थात् वैकल्पिकः प्रवृत्तः भवति। तर्हि कः प्रत्ययः स्यात्, तत्र कप् प्रत्ययः भवति। तेन यत्स्मात् बहुव्रीहि समासान्तः विहितः स शेषः
तस्मात् विभाषा कप् प्रत्ययः भवति। भाषा अर्थात् विकल्पेन भवति। बहवः खट्वाः अस्मिन् गृहे तर्हि बहुखट्वकः, बहव्यः मालाः सन्ति यत्र तो बहुमालकः, बहव्यः वीणाः यत्र सन्ति बहुवीणकः, बहवः खट्वाः बहुखट्वाकः, बहवः मालाः बहुमालाकः, बहवः वीणाकाः इति बहुवीणाकाः। एवमेव बहुभीषु अत्र बह्व्यः खट्वाः यस्य इति बहुखट्वः, बह्व्यः मालाः यस्य बहुमालाः, बह्व्यः वीणाः यस्य इति बहुवीणाः। तो अत्र सर्वत्र किं भवति, अत्र बहुवीणकः बहुखट्वाकः बहुमालाकः बहुवीणाकः इति कौ प्रत्यय पक्षे बहुखट्वाः बहुमालाः बहुवीणाः इति प्रयोगः जायते। प्रश्नः भवति कथम् अनृक्कं साम इति अत्र प्रयोगः कथं जातम्। अनृक्कं साम अविद्यमानाः ऋचः यस्मिन् तत् अनृक्कं साम इति कथं भवति। बहुवृक्कं सूक्तम् इति कथं भवति। यावता विहिता अत्र सामान्येन समासान्तः ऋक्पूर्वधू इति। तो एवं अत्र चिन्तनं चलति। येषाम् इति किं प्रियपथः प्रियधुरः अत्र शेषात् यतो हि अत्र ऋक्पूर्वधूपथा मानक्षे इति सूत्रेण अत्र अप्रत्ययः कृतः वर्ततः शेषत्वेन तस्य ग्रहणं भवति इत्यर्थः इति एतस्य तात्पर्यम्। पश्यामस्तावत् भाष्यग्रन्थम् एतद्विषये। शेषात् इत्युक्ते को नाम शेषः इति प्रश्नः। उत्तरं भवति याभ्यः प्रकृतिभ्यः समासान्तः न विधीयते स शेषः। एतस्य विचारः अत्र स्पष्टः भवति। किमर्थं पुनः शेषग्रहणं क्रियते। याभ्यः प्रकृतिभ्यः समासान्तः विधीयते ताभ्यः कन् प्रत्ययः न भवेत् इति कृत्वा अत्र समासान्त प्रत्ययः अत्र अनेन सूत्रेण विधीयते कन् प्रत्ययः। याभ्यः प्रकृतिभ्यः समासान्तः विधीयते ताभ्यः कन् न भवेत् इति कृत्वा नहीं तब उच्यते तत् प्रयोजनं तु न वर्तते। ये प्रतिपदं विधीयन्ते ते तत्र बाधकाः अपि भविष्यन्ति। अर्थात ये तत्तत्पदम् उच्चार्य यथा ऋक्पूर्वभूत तथा मानक्षे इति रूपेण तत्र तत्पदम् उच्चार्य यदा समास विषये ते समासान्त प्रत्ययं विदधति ते शेषाद् विभाषा इति सूत्रं प्रबाद्य तेन सूत्रेण अत्र यतैः सूत्रैः तत्र कार्यं स्वयमेव भविष्यति। अतः एतत् प्रयोजनं न भवितुमर्हति। ये प्रतिपदं विधीयन्ते ते तत्र बाधकाः अपि भविष्यन्ति। अनवकाशाः हि विधेयाः बाधकाः भवन्ति सावकाशः समासान्तः। उच्यते अनवकाशाः विधेयाः बाधकाः भवन्ति समासान्तः सावकाशः वर्तते। तो यदा सावकाशाः वर्तन्ते तदा न तत्र बाध्यबाधकभावः। प्रश्नः भवति कः अवकाशः। तो हि विभाषा कप् यदा न कप् तदा सः अवकाशः भवति। कपः प्रसंगे उभयं प्राप्नोति परत्वात् कप् प्राप्नोति तस्मात् शेष ग्रहणम् अत्र करणीयम्। पुनः प्रश्नः भवति किमिदं शेष ग्रहणं कप् अपेक्षं वर्तते अथवा कप् निरपेक्षं वर्तते इति प्रश्नः भवति। इदं शेष ग्रहणं कप् अपेक्षं वर्तते यस्माद् कप् न विहितः इति आहुषित समासान्तापेक्षं वर्तते यस्मात् बहुव्रीहि समासान्तः न विहितः। अर्थात अत्र तात्पर्यं भवति अत्र अन्यः समासान्तः प्रत्ययः जातः कप् प्रत्ययो न विहितः एवं भूतः अत्र शेषत्वेन गृह्यते अथवा समासान्तापेक्षं वर्तते यस्मात् बहुव्रीहि समासान्तः कश्चन न विहितः सः शेषत्वेन गृह्यते। किमत्र करणीयम्। भाष्यकारः अत्र प्रश्नस्य उपरि प्रश्नं वदति किञ्चातानेन किम् आयातम्। एतद्विषये तत्र कैयटः कथयति पूर्वं याभ्यः प्रकृतिभ्यः
सामान्येन उक्तम ततः विशेष ज्ञापनाय अत्र प्रश्नः वर्तते। यद्यपि कब अपेक्षे शेषत्वे शेषग्रहणं तत्र अनर्थकं मे प्रतीयते। यद्यपि कब अपेक्षे शेषत्वे शेषग्रहणम् अनर्थकम् अंतरेणापि शेषग्रहणम् अशेषात् नित्यं कप विधान सामर्थ्यात् अत्र भवति तद्विषये उच्यते यत् विधान सामर्थ्यात् विभाषित कप प्रत्यय प्रसंग भावेन अत्र यद्यपि कवपेक्षे शेषत्व शेषग्रहणम् अर्थकम् अंतरेणापि शेषग्रहणम् अशेषात् नित्यं कप विधान सामर्थ्यात् अतः विभाषित कप प्रसंगाभावात् शेषादेव कप विकल्प विज्ञानात् अत्र वर्तते तथापि विचार मात्रम् अत्र क्रियते इति तस्य तात्पर्यं वर्तते। अतः अत्र किंचातः इति उक्तं वर्तते। तत्र भाष्यकार समादधाति यदि विज्ञायते कवपेक्षम शेषः अर्थात अन्य समासांतर प्रत्यय विहिता कप प्रत्यय न विहिता एवं रूपेण गृह्यते तदा अनृचः बहुऋचः इत्यत्र प्राप्नोति। अत्र ऋकुरधु पथा मानक्षे इति सूत्रेण अत्र अप्रत्ययः संजातः वर्तते। अत्रापि स्यात् कप प्रत्ययः। अथ समासान्तापेक्षम् यदा उच्यते यदा कस्यचित् समासांत प्रत्यय यत्र न संजातः एवं भूतः सः शेषः गृह्यते यदा इत्थम् उच्यते असमासान्तापेक्षम् अनृक्कं साम बहुवृक्कं सूक्तम् इति न सिद्ध्यति। एतस्सिद्धि कथं स्यात्। अस्तु कवपेक्षम् कथम् अनृचः बहुऋचः इति तो विशेष एतत् वक्तव्यम्। अनृचः माणवे बहुऋचश्चारण्याख्यः तो विशेष विहितत्वात् तत्र बाधकः भवति कपः। इदं तर्हि ऊधसो नङि स्त्रीग्रहणं चोदितं तस्मात् क्रियमाणे प्राप्नोति अत्रापि प्राप्नोति उच्यते। एवं तर्हि नैवं कमपेक्षं शेषगणं नापि समासान्तापेक्षं तर्हि किं तर्हि वर्तते अनन्तरः यः बहुव्रीह्यधिकारः सः अपेक्षते। अनन्तरे बहुव्रीह्यधिकारे यस्मात् बहुव्रीहेः समासान्ता न विहितः तत्र स्यात् इति तात्पर्यम्। तदा उच्यते अत्र अनृचः बहुऋचः इत्यत्र बहुव्रीहि समासः एव वर्तते कथमत्र भवितुमर्हेत्। तो उच्यते वक्तव्यमेतत् अनृचो माणवे बहुवश्चरणाख्यायाम् अर्थात् विशेष विहितत्वात् तत्र कप प्रत्ययः न भवति इति तात्पर्यम् आह। अत्र कैयटस्य कथनमपि किञ्चित् अपेक्षितं वर्तते तद्विषये किञ्चित् अस्माभिः विलोकनीयम्। वक्तव्यमेवैतत् इति प्रतीकमादाय कैयटः कथयति यद्येवं समासान्तापेक्षेपि शेषत्वेन अनृच बहुव्रचयोः विशेषण वचनात् अन्यत्रात् ऋक् बहुवृक्योः पक्षे कपः सिद्धत्वात् कस्यचित् दोषस्य अप्रसंगात् किमर्थम् अनन्तर बहुव्रीह्यधिकारापेक्षा शेष आश्रियते। बहुव्रीह्यधिकाराच्च तत्पुरुषादिभ्यः कपः अप्रसंगः किंच उपदशा इत्यादौ पक्षे कप प्राप्नोति। अनन्तरे बहुव्रीह्यधिकारे डचः विधानात् तथा प्रियपथः प्रियधुरः इत्यत्राय प्राप्नोति। तस्मात् समासान्तापेक्षमेव शेषत्वम् आश्रयणीयम् इति चिन्त्यम् एतद् भाष्यम् इति रीत्या एतद् भाष्यस्य विषये चिन्तनीयत्वम् अत्र कथितवान्। अत्र भाष्य विषये चिन्त्यम् इति कथनं न सहते नागेशः। अतः नागेशः अत्र चिन्त्य इत्यस्य अत्र समाधानं प्रस्तौति। वस्तुतस्तु पूर्वोक्त पक्षोपमर्देनैव भाष्यस्य प्रवृत्तेः अनन्तर बहुव्रीहि प्रेक्ष्या शेषग्रहणम् एव उचितम् प्रियः पन्थः यस्य इत्यर्थे प्रियपथिका इत्यादेः पक्षे सिद्धिरेव च प्रयोजनम् भाष्यादिष्टत्वस्यैव लाभात् समासान्तः इति सूत्रस्य उच्चधुरः इति प्रयोगस्तु कवभाव पक्षे बोध्यः
न च समासान्ता समास सामान्यपेक्षत्वेन रिक्पुः इत्यादेः अंतरंगत्वात् कथम बाधित्वात् तस्य प्रवृत्त्यापत्तौ कथम प्रियपथिकः इष्ट इति वाच्यम् तस्यापि बहुव्रीहि तथा तस्यापि प्रकृति विशेषापेक्षत्वेन समत्वात् सामान्यापेक्षत्वेन अंतरंगत्वाच्च भाषे क्वापि अनाश्रयेण च न बहुव्रीहो सत्यक्षणो इत्यतः पूर्वमेव कप प्रकरण पाठेन विशेष विधिभिः परत्वात् बाधेनैव सिद्धौ तदर्थक शेष ग्रहणं व्यर्थम् इति वाच्यम् विभाषा श्यावा इत्यादि विषय पक्षे कवापत्तेः मम तु अनुक्त समासान्त बहुव्रीहित्वाभावात् न दोषः इति सुधिया विचारयन्तु। तात्पर्यम् एवं वर्तते यद् भाष्यकारस्य कथनस्य तस्मात् समासान्तापेक्षत्वेन शेषत्वाश्रयणीयम् इति चिन्त्यम् एतद् भाष्यम् इति रीत्या अत्र तस्य प्रयोजनम् अत्राह तत्र कैयटः तस्य विषये अत्र समाधानं प्रस्तुतवान् किन्तु अत्र वस्तुतः किम् आकलनीयम् इति प्रतीयते यतोहि अत्र भाष्यकारः कथयति एवं तर्हि नैव कवपेक्षं शेषणं नापि समासान्तापेक्षम् अनंतर यो बहुव्रीह्यधिकारः सः अपेक्षते अनंतरे बहुव्रीह्यधिकारी अस्मात् बहुव्रीहे समासान्तो न विहितः इति एवं रूपेण तस्य विषय चिन्तनं कृतवान्। तो उभय निरपेक्षं वर्तते किन्तु नागेशः कैयटः अत्र समासान्तापेक्षं कवं मन्यते अतः तत्र भाष्यग्रन्थं तत् चिन्त्यते। वस्तुतः अत्र एतत् यद् भाष्यं यद् वर्तते तत् केवलं तस्य विषये निरासार्थमेव वर्तते वस्तु समासान्तापेक्षमेव तत्र शेषग्रहणं वर्तते इति स्वीकरणीयम् इति भाष्यस्य तात्पर्यं वक्तुं शक्यते। तथैव नागेशोऽपि तं ग्रन्थं यथा कञ्चित् तस्य तत्र संगतिं दर्शितवान् इति वक्तुं शक्यते। अग्रे तावत् ईयसश्च इति सूत्रं वर्तते। ईयसस्य इति सूत्रस्य विषये अत्र काशिकाकारः कथयति यत् ईयसन्ताद् बहुव्रीहे कप् प्रत्ययः न भवति। सर्वा प्राप्तिः प्रतिषिध्यते अत्र अर्थात ईयस शब्दान्तः यः बहुव्रीहि वर्तते तत्र न कश्चिदपि समासान्त प्रत्ययः भवति। यथा बहवः श्रेयांसः अस्य इति बहुश्रेयान् अत्र शेषाद् विभाषा इत्यस्य प्रतिषेधः भवति। ह्रस्वत्वमपि न भवति ईयसः बहुव्रीहे पुंवति इति वचनात्। एवं एतस्य व्याख्यानं काशिका ग्रन्थे आयातम्। भाष्यकारः अत्र किं प्रस्तौति तावत् विचारयामः। भाष्यकारः कथयति ईयसः उपसर्जन दीर्घत्वञ्च ईयसः उपसर्जन दीर्घत्वञ्च वक्तव्यं बहवः श्रेयस्या इति बहुश्रेयसी अत्र विद्यमान श्रेयसी इति अत्र भवति। ईयसः उपसर्जन दीर्घत्वम् उपसर्जन दीर्घ उपसर्जनस्य दीर्घत्वम् अत्र करणीयम्। दीर्घत्वं बहुश्रेयसी इति भवति। अत्र उपसर्जन भवति श्रेयसी बहवः श्रेयस्याः अस्य अत्र श्रेयसी शब्दः विशेषणत्वेन जातः उपसर्जनं भवति तस्य दीर्घत्वं जायते। अर्थात ह्रस्वापवादः अयं दीर्घः अत्र ह्रस्वः न भवति इत्यर्थः। पुंवचनात् सिद्धम् भाष्यकारः कथयति पुंवचनात् सिद्धम् अर्थात पुंवचनात् सिद्धं पुंवद् भावः अत्र भवति। ईयसः बहुव्रीहो पुंवद् वचनम् तो पुंवद् वचनात् पुंवद् भावात् तत्र ह्रस्वः न भवति तेन बहुश्रेयसी इत्येव स्वरूपं तस्य सिद्ध्यति इति तात्पर्यमाह। अत्र प्रदीपकारः पुंवचनात् इति विषये कथयति गोश्रीरुत्सर्जनस्य इति ह्रस्वः यः प्राप्तः सः पुंवद्भावेन विनिवर्तते यथा पुं विषयस्य ईकारस्य ह्रस्वः न भवति एवं ईयसः परस्य अपि ईकारस्य श्रवणं भवति तस्य ह्रस्वः न भवति। बहुश्रेयसी इत्यत्र हलङ्यादिलोपे अत्र विवदन्ते अत्र विवादः भवति। केचन कथयति हलङ्यादिलोपेन अत्र न भाव्यं ज्ञापो स्त्री प्रत्ययोर्ग्रहणात् स्त्री प्रत्ययचानुपसर्जने न इति निषेधः सत्त्वा तदादिनियमाभावात् अत्रोपसर्जनात्वात् गीपः तदानियमात् हलङ्यादिलोपस्य प्रसंगाभावात्
इति कथयन्ति। अन्ये कथयन्ति यत् दीर्घायणं तत्र ह्रस्वनिवृत्त्यर्थं कृतं वर्तते। अतिखट्वः इत्यत्र लोपो मा भूत्। यदि च उपसर्जने तदादि नियमः स्यात् तदा ह्रस्वात् लोपस्य प्रसंगाभावात् तद व्यावृत्त दीर्घायणं न कुर्यात्। कृतं तु यथेष्टम उपसर्जनादपि दीर्घात् लोपम ज्ञापयति बहुश्रेयसी इति सिद्धमिष्टम एव रूपेण अनयोः तत्र मतयोः विचारः अत्र दर्शितः प्रदीपकारेण। तो इत्थम् एतस्य पंचमाध्यायस्य भाष्यस्थस्य सूत्रस्य ईयसश्च व्याख्यानं सम्पन्नम्। अनेनैव रीत्या एतस्य अध्यायस्यापि भाष्यस्य पूर्णतः संजाता। अत्र विरम्यते। सर्वेभ्यो नमः। जयतु संस्कृतं, जयतु भारतम्।